ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। तुमन अंत रूप तुमनंत रूपानां पदानां अव्ययसंज्ञा भवति। तुमन इति कृत् प्रत्ययः धातोः भवति, तेन कृदन्तं सिद्ध्यति अव्यय कृदन्तं। कृदन्तं प्रातिपदिकं भवति, प्रातिपदिकात् सुपः प्रातिपदिकात् सुप् प्रत्ययस्य लोपः भवति, अतः अव्यय संज्ञकः भवति तुमन् प्रत्ययान्त शब्दः। तुमन् प्रत्ययं योजयित्वा धातोः यदि ह्रस्व इक् उपदा वर्णः अस्ति धातौ, अथवा अन्ते इगन्त अन्ते इक् वर्णः, तुमन् प्रत्ययेन अकित्वात् न कित् न ङित् न गित्, तेन अङ्गकार्यं न निषिध्यते भवति एव। अतः अङ्गकार्यं कृत्वा प्रत्ययः यदि धातुः सेट् भवति तर्हि प्रत्ययेन इट् आगमः अपि योक्तव्यः। तदनन्तरमेव अङ्गकार्यं कर्तव्यम्। इट्टागमं कृत्वा तदनन्तरम् एव इटागमः तद्गुणीभूतः भवति। इट्टागमः यदा भवति तत् अन्तरङ्गं भवति। अतः इट्टागमं कृत्वा एव अन्यानि कार्याणि कर्तव्यानि। यदि धातुः सेट् भवति, अत्र तुमन् वलादि आदधातुक प्रत्ययः अत्रापि सेट् भवति एव। अतः इट् आगमं कृत्वा अनन्तरम् अङ्गकार्यं कृत्वा तदनन्तरं सन्धिकार्यं करणीयम्। एतदेव प्रक्रिया। तुमनन्त शब्दानां निष्पत्ति प्रक्रिया अस्माभिः अवर्णात् आरभ्य
तवर्गपर्यन्तं धातूनां तुमनन्तरूपाणि दृष्टानि। वयं दृष्टवन्तः किल तुमनन्तरूपाणि। गतवर्गे दकारादि पर्यन्तं दृष्टवन्तः। दकारः तृतीयवर्णः तवर्गस्य तृतीयवर्णः तत्पर्यन्तम्। अद्य दकारात् आरभ्य तानि चित्रूपाणि धातोः तुमनन्तरूपाणि पश्यामः। अत्र पश्यतु, धातुः अस्ति धा धातुः। धा धातुः दुधाञ्च धारणे इति जुहोत्यादि इत्युक्ते तृतीय गण धातुः धा धातुः। दुदाञ्च धारणपोषणयोः आकारान्त धातुः। आकारान्त धातुः सेट् वा अनिट् वा। आकारान्त धातवः सर्वे आकारान्त धातवः अनिटः अनिटः एव। कारिका स्मर्यते वा? तत्र किम् उक्तम्? ऊकारान्त ऋकारान्त केचित् उकारान्त अपि उकारान्तः इकारान्तः सन्ति। तत्र आकारान्त धातवः न सन्ति। कृपया पश्यतु, के धातवः अजादिधातवः क्षम्यताम् अजन्तधातवः। के धातवः अजन्तधातवः सेटः इति अत्र अस्यां कारिकायाम् उक्तम् अस्ति। ऊदृत् ऊकारान्तः ऋकारान्तः अन्ते इत्युक्ते अन्ते अन्त्यवर्णः। ऊकारान्तधातवः ऋकारान्तधातवः केचित् उकारान्त ऋकारान्त ह्रस्व इकारान्त धातवः अत्र उक्ताः। ते सर्वे सेट् धातवः। तदेव अत्र आवली रूपेण तदेव अत्र उक्तम् अस्ति। आकारान्त धातुः अस्ति वा अत्र आवल्यां? न। अतः सर्वे आकारान्त धातवः अनिट् धातुः अनिटः इति मन्तुं शक्यते। अथवा धातुपाठं दृष्ट्वा तत्र द्रष्टव्यं धातोः अचः स्वरः कः इति, अनुदातः वा इति द्रष्टव्यं। दृष्ट्वा यदि अनुदातः भवेत् तर्हि अनिट् एव। अतः सर्वे आकारान्त धातवः अनिट् धातवः। तेन इट् आगमं न भवति। प्रत्ययस्य इट् आगमः न भवति। इट् आगमः तुमुन् प्रत्ययस्य तुम् एव रूपम्। आदधातुक वलादि प्रत्ययः यद्यपि वलादि आदधातुक तथापि इट् आगमः न भवति। अनिट्वात् धातुः अनिट् धातुः तेन इट् आगमः न भवति। तेन रूपं धातुम् इति रूपम्। आधातुं विधातुम् इति उपसर्गिक रूपाणि अपि सन्ति। आपूर्वक धा प्लस्तुम् आधातुम् विधातुम् प्रधातुम् सन्धातुम् इति रूपाणि। अनन्तरं दाव् इति धातुः वकारान्त धातुः। एषः धातुः सेट् वा अनिट् वा द्रष्टव्यम्। वकारान्त धातुः अत्र धावितुमिति रूपम् अस्ति। सेट् इति अन्यरूपम् अपि अस्ति। धोतुम् इति
अन्य रूपमपि अस्ति। अकारान्त धातुः कुत्र अस्ति? अकारान्त अत्र पश्यतु। अन्तस्थवर्णान्तधातवः न सन्ति। इकारान्त वकारान्त रेफान्त लकारान्त धातवः न सन्ति। ते सर्वे सेट् सेटः एव। अन्तस्थवर्णाः सन्ति वा? अन्तस्थवर्णान्त धातवः न सन्ति अत्र आवल्याम्। अतः ते सर्वे सेट् एव। तेन रूपं किं भवति? तेन रूपं धावितुम् इट्टागमः भवति एव। अवश्यं भवति एव धावितुम्। क्षम्यताम्, अन्यरूपं नास्ति, केवलम् एकमेव रूपं, धावितुम् एव रूपं, न तु अन्यरूपं। धाव् धातुः सेट् धातुः, अतः एकमेव रूपम्। अन्तस्थवर्णान्तधातवः सेटः एव, अतः इट्टागमः भवति प्रत्ययस्य। इट्टागमं कृत्वा धावितम् इति रूपम्। अन्य धातु दु धातुः, दु विदूनने धातुः दूञ् कंपने विदूनने इति तुदादिगणे अपि वर्तते, क्रयादिगणे अपि वर्तते। कंपने अर्थे धू धातुः। एषः धातुः क्रयादिगणे अपि वर्तते, स्वादिगणे अपि। तत्र वेट् भवति, अन्यत्र सेट् भवति। इदानीं पश्यतु, दु इति ऊकारान्त धातुः। ऊकारान्त धातवः किमुक्तम् अत्र? ऊकारान्त सेट् एव। किन्तु अन्यत्र उक्तं विकल्पेन इट् भवति इति। कुत्र? पश्यतु, अन्यत्र सकारादिधातवः ऊदिधातवः कुत्र अस्ति? एकनिमिषं। दूञ् दून् ऊदित्। अत्र पश्यतु, ऊकारान्त धातुः दूञ् कंपने स्वादिगणे क्रयादिगणे अपि अस्ति, तुदादिगणे अपि धातुः अस्ति, दू धातु। तत्र तत् वेट्, किन्तु अत्र स्वरति सूति सूयति ढूञ् इति ङित्वात् एषः धातुः गणद्वये वर्तते। स्वादिगणे वर्तते, क्रयादिगणे वर्तते। 5th conjugation, 9th conjugation, 6th conjugation तुदादिगणे अपि वर्तते, किन्तु तत्र दु एव धातुः। तत्र दु इति ऊकाराद धातुः सेट्। किन्तु अत्र अस्मिन् सूत्रे धूञ् इति क्रयादिगण धातुः तथा स्वादिगण धातुः, तेन अत्र सूत्रेण उक्तम् अस्ति। किम् उक्तम् अस्ति? धूञ् इति धातुः सेट् इति वेट् इति उक्तम् अस्ति। कथं वेट्? ऊदितो वा एते धातवः तथा ऊदितः धातवः वेट् वा इति विकल्पेन इट् भवति। अतः एते वेटः धातवः।
एतः वेटः वेट् धातुः वेट् धातवः अतः दूञ् इति स्वादिगण धातुः तथा त्रयादिगण धातुः एतौ धातु वेटौ भवति विकल्पेन इट् आगमं कृत्वा रूपद्वयं सिद्ध्यति इदानीं पश्यतु दू प्लस तुमुन् अनिट् कृत्वा प्रथमं यदि धातुः अनिट् पक्षे किं रूपम् अनिट् कृत्वा धातु प्लस तुम् आदधातुक प्रत्ययः न तु कित् ङित् गित् अतः अङ्गकार्यं भवति एव दोतुम् इति एकं रूपम् इट् पक्षे किं रूपं दू प्लस इतुम् इट्टागमं कृत्वा तत्रापि अङ्गकार्यं भवति एव दो अनन्तरं सन्धिकार्यं दौ दवितुम् अतः तुदादि यदि दूञ् धातुः यदि धातुः दूञ् भवति तर्हि वेट् भवति तस्य रूपद्वयमस्ति दोतुं दवितुम् इति रूपं त्रयादिगणधातोः स्वादिगणधातोः रूपद्वयमस्ति दोतुं दवितुम् यदि धातुः तुदादिगणधातुः भवति तर्हि एकमेव रूपं तेट् एव दवितुम् इति एकम् एव रूपम् अनन्तरं दृ धातुः ऋकारान्त धातुः न दृश्यते अत्र कुत्र अत्र ऋकारान्त केचित् ऋकारान्त धातवः सन्ति वृङ्गता अत्र द्वौ धातु एव स्तः कुत्र अस्ति दृ नास्ति अतः दृ धातुः सेट् वा अनिट् वा अनिट् अतः इट् आगमः न भवति दृ प्लस तुमुन् योजयित्वा तेन दर् प्लस तुम् दर्तुम् इति रूपम् तद्वत् ध्या आकारान्त क्षम्यतां न तु ध्या द्वा यै एव न तु द्वा धातुः द्वा इति युक्ते शङ्कान् दद्मु पृथक् पृथक् द्वा टु ब्लो दमति धमतः दवन्ति एतदपि आकारान्त धातुः धा धातुवत् अनिट् धातुः एव इट्टागमः न भवति तेन धुमातुं टु ब्लो शङ्कं धुमातुं टु ब्लो द काञ्च् यै धातोः रूपं यै प्लस तुमुन् एजन्त धातोः अशिति प्रत्यये परे किं भवति एजन्त धातुः आकारान्त धातुः भवति द्या एचकस्थाने आकारादेशं कृत्वा या इति रूपम् अतः आकारान्त धातुः सर्वे आकारान्त धातवः अनिटः एव तेन ध्या प्रस्तुं ध्यातुम् इति रूपम् ध्यातुम् तद्वत् द्वंस् धातुः अस्ति द्वंस् अत्र उपदा वर्णः नकारः जलि परे किं भवति अपदान्त नकारस्य अनुस्वारादेशः अतः एव अनुस्वारः दृश्यते द्वंस् इति द्वंस् सकारान्त धातुः द्वंस् प्लस तुमुन् टेट् वा अनिट् वा द्वंस् प्लस तुमुन् सेट् धातुः तत्र न सकारान्त धातुषु न दृश्यते द्वंस् सेट् एव ध्वंसितुम् इति रूपम्
अत्र उपदानकारः दृश्यते, किन्तु यदि ता प्रत्ययः भवति तर्हि किं भवति? दुम्स् प्लस् ता, ध्वस्तः उपदानकारः अस्ति, तस्य कीदृशः नकारः? कीदृशः धातुः? अनिदितः धातुः नकारः अत्र अस्ति। धातुः न तु इदित् धातुः। इदित् धातुः नुम् भवति, तेन उपधावर्णः नकारः भवति, किन्तु अत्र यद्यपि उपधानकारः दृश्यते तथापि धातुः न इदित्, अतः अनिदित्। अनिदित् धातूनाम् उपधा अलन्त अनिदित् धातूनाम् उपधानकारस्य इति ङिति प्रत्यये परे लोपः भवति, तेन ध्वस्त इति रूपम्। किन्तु अत्र उपधानकारः अनुस्वाररूपेण दृश्यते एव। कथं? प्रत्ययः न तु कित्, अतः नकारः उपधानकारस्य लोपः न भवति। अनन्तरं नद् धातुः दकारान्त धातुः, तदपि सेट् एव, नदितुम् इति रूपम्। नन्द धातोः औपदेशिक रूपं नदी। वयं जानीमः तत्र औपदेशिक धातूनाम् आदिनकारस्य स्थाने दन्त्यनकारादेशः धातुः इदित् धातुः भवति। इदित्वात् पदा तत्र नुम् भवति, तेन नन्द इति रूपम् किल। नन्द प्लस् तुम्, तदपि सेट् एव, नन्दितुम्, आनन्दितुम्, नन्दितुम् इति रूपम्। नद् इति अन्यः धातुः अस्ति, तदपि सेट् एव, नदितुम्। नम् धातुः सेट् वा निट् वा? मकारान्त धातुः। वदतु। मकारान्त अनिट् एव। नम् प्लस् तुम्, तेन अपदान्तमकारस्य अनुस्वारादेशः, अनन्तरं परस्सवर्णः नन्तुम् इति रूपम्। टु सल्यूट्, नन्तुम्। नर्द धातुः भवादिगणे वर्तते। नर्दति, नर्दतः शब्दे टु शौट्, टु मेक् सौण्ड। गर्जनम् धातुः सेट् एव, नर्दितुम्। नश् धातुः रूपम् शकारान्त धातुः, सेट् वा अनिट् वा? शकारान्त धातुः। नश् अस्ति वा अत्र? अस्ति वा नास्ति वा? नास्ति, सेट्। अत्र रदादिगणे शकारादि अत्र अस्ति नश् धातुः। कुत्र? रदादि दिवादिगणस्य अन्तर्गणः रदादिगणः, तत्र वर्तते नश् धातुः। रदादिभ्यश्च इति सूत्रेण रदादि अन्तर्गण धातवः वेटः भवन्ति, तेन नश् धातुः वेट्। अतः रूपद्वयं भवति नश् धातोः। नश् प्लस् तुम्, शकारस्य शकारान्त धातूनां जलादिप्रत्यये परे मूर्धन्यादेशः, अनन्तरं ष्टुत्वं कृत्वा नष्टुम्। किल नष्टुम् इति रूपम्।
नश् धातु शकारान्त धातुः शकारान्त धातूनां मूर्धन्य शकारः आदेशः भवति वा? Yes or no? Yes. I hope all of you following. Yes. Yeah. Yes. नश् धातोः रूपं तत्र शकारस्य स्थाने शकारः आदेशं कृत्वा नष्टमिति रूपं। किन्तु अन्यसूत्रमस्ति तेन probably would have seen अस्माभिः कुत्रचित् दृष्टमेव नस् जलोर् इति सूत्रमस्ति। किं सूत्रं चिन्तयामि तत् 7158 तत्र I think I taught you मस्ट् धातु नश् धातु जलादि प्रत्यये परे नश् धातु जलादि प्रत्यये परे नुम् भवति इति। We have seen that somewhere. Yes, yes. Somewhere we have seen, but I don't know where. मस्ट् धातु तथा नश् धातु जलादि प्रत्यये परे it will get num section num agama अस्माभिः दृष्टं नुम् शत्रन्त तत्र नंस्यति. yes seen नंस्यति same thing नश् प्लस तुम जलादि प्रत्यये परे नश् धातुः तथा मस् धातुः मस्जि नशोर जली सूत्रेण जलादि प्रत्यये परे नुम् भवति तेन नंश्। तो नंश् उपदानकार यद्यपि धातुः अनिट् धातुः तथापि विशेष सूत्रमस्ति मस्जि नशोर जली तेन नुम् भवति। नुम् कृत्वा अनन्तरमेव षत्वं करणीयम्। तेन नंष्टुम् अपदान्तनकारः तस्य अनुस्वारादेशः अपि भवति परस्वरः न भवति परः तु शर्वर्णः न तु यै नंष्टुम् इति रूपं न तु नष्टुम् अनिष्टरूपं नंष्टुम्। अनिट् पक्षे नंष्टुम् इट् पक्षे नश् प्लस् त्वा नश् प्लस् तुमन् नश् प्लस् तुमन् तत्र इकारः अनन्तरं नुम् अहं करणीय किल yes or no नुम् भवति वा न भवति जलादि प्रत्यये परे एव नुम् अत्र इट् आगमेन प्रत्ययः तु जलादिः चकारस्यापि मूर्धन्यषकारः न भवति जलादि प्रत्यये जल् वर्णे परे एव अत्र अजादि प्रत्ययः अस्ति नुम् अपि न भवति तेन किं करणीयम् मेलनमेव नशितुम् इति रूपं नंष्टुम् नशितुम् अत्र एतत् नश् धातोः जलादौ परे नुम् नुम् भवति नश् धातोः अपि तेन नंष्टुम् नशितुम् इति रूपद्वयम्। अनन्तरं नग् धातुः नः बन्धने उपानः अस्माभिः दृष्टम् उपानः इति स्त्रीलिङ्ग शब्दः अकारान्तः स्त्रीलिङ्गः उपानः शब्दः नग् पूर्वक अकारान्त पूर्वक उपसर्गिक उपसर्गाणां दीर्घः अपि आदेशः भवति केन इति सूत्रेण। अनन्तरं नग् प्लस् क्विप् प्रत्ययं योजयित्वा तेन कृदन्तं सिद्ध्यति प्रातिपदिकं भवति नग् इति उपानग् इति रूपम् उपानग् इति अकारान्त शब्दः उपानग् प्रथमा विभक्ति एकवचनं किम् उपा It is lop. That su becomes lopa, no? सुप्रत्यय से लोपः। ओके देन
So it says upanaha. Upanaha. Katham upanaha? We have seen, I think, this shabda in Dattam, We have seen, etc. yes. Yes. दत्तम न भवति गत्तम न भवति किंतु विशेष सूत्रमसि नहोदः तेन नख धातोः अकारान्त नख धातोः पदान्ते अथवा जलिपरे दकारः आदेशः भवति विशेष सूत्रम् अकार of नख धातु will be replaced by dakara at the end of the padam or followed by jal apavadatu this dhatvam remember हलादि हलादि धातोः ढकारादेशः भवति पदान्ते और जलि परे like we have seen ruk dhatu example ruk plus tum what will happen ruk dhatu hakaranta dhatu followed by jal this will be replaced by dakara Dakara. and after that this also will become do then do then angakaryam of course will happen before rodum we have seen this before Yes. Dakaradesha. Now here Dakaradesha will not come. Kintu Hakarasya Dakaradesha Nahodaha Nagdatoho Hakarasya Dakaradesha Bhavati Padante Jalipare. Va. Therefore Upanad iti Padam Ante Kimasti Jalvarnaha. Yashadesham Kurtva Upanad. Vikalpena Charapi Bhavati Upanad. Atah Rupam Upanad atava Upanat Upanaho Upanagaha. Upanag means what? Shoes, slipper. It is Nagbandhane, that which binds. So Nagbandhane. Upanag means Padau Upanakhyate. Iti Upanagaha. Upanagam, Upanaha, Upanagaha, Upanaha, Upanadhyam, Upanadbihi, Upanahe. Simple Shabda. You can easily decline after that. So Nagdatuhu. Atra Nag plus Tum. Dhatuhu Anid Dhatuhu. Tena किं भवति नग् धातोः हकारस्य दकारादेशः भवति मूर्धन्य नग् धातु नहोदः इति सूत्रेण दकारादेशः कृत्वा जषन्तानां धातूनाम् उत्तरस्य दकारस्य अथवा तकारस्य दकारादेशः भवति धुम् जल जली परे जष्टुम टू तेना जश आदेशः नग नगदुम नगदुम इति रूपम to bind. Understand? Any doubt? Nagdum. If you have doubt, please ask. I take it for granted you know. Nath dhatu. गुरुजी हकार स्थाने धकार भवति या घकार घकार I thought हकार स्थाने धकार भवति then जष्टुम yes. नत्तुम Akarasya स्थाने dhakarah. Okay, then जष्टुम sorry then tu ta will become dha. Then jashtvam to dhakara will become dakara. Oh, sorry. I wrote it wrong. Nagdum only, not Nagdum. Not Nagdum, Nagdum only. My typing. Nath dhatuhu. Bhadigana, Nath dhatuhu. Set. Nath plus tum. Nathitum. Nidhi. Aupadeshika. Rupam Nidhi. Kim Rupam? Ninditum. Ninda. Dhatvadehe Mudannakarasya Nakaraha. Iditvatnum. Ninditi. Nind plus tum. Ninditum set. Rupam Ninditum. Ni dhatuhu. Bhadigana. Ubhayapadi.
धातुः नी धातुः अनिट् नेतुम् आनेतुं नेतुं राइट नीतः नेतुम् इति रूपं नी प्लस तुम नेतुम् अनिट् एव ईकारान्त धातुः अनिट् धातुः तत्र आवल्यं नास्ति अतः आवल्यां सेटः एव उक्ताः ईकारान्त नी धातुः नास्ति तत्र अतः अनिट् एव नुद् धातुः अपनुदति नुदति नुद् नुद् धातुः तुदादि गणधातुः एतदपि अनिट् एव नुद् प्लस तुम नु नो चर्तुं कृत्वा नोत् नोत्तुम् इति रूपम् अन्तिम धातुः सवर्गस्य नृत धातुः नृत्यति तुदादिगण धातुः नृत् नर्तितुम् नर्तितुम् नर्तितुं नर्तितुं स्टेट् स्टेट् अहं कृत्वा आगितुम् अनन्तरम् अङ्गकार्यं करणीयं नर् नर्तितुम् अनन्तरं पवर्ग धातुः अग्रिमकक्षायां पश्यामः पवर्ग धातोः रूपम् इदानीं त्वा प्रत्ययान्त रूपम् किं दृष्टं तत्र त्वा प्रत्ययविषये कानि चित् सूत्राणि इत्युक्ते केचित् नियमाः दृष्टवन्तः किल किं तत् एकवारं इयन् आदेश इयङ् आदेश पुनः एकवारं झटिति पश्यामः तत् रूपम् एतत् ज्ञातम् विवर्णान्त धातूनाम् अजादिप्रत्यये परे इयङ् आदेशः भवति वर्णान्त धातूनाम् अजादिप्रत्यये परे उवङ् आदेशः किन्तु अनेकाचः विवर्णान्तस्य अङ्गस्य असंयोगपूर्वस्य अजादिप्रत्यये परे यन् आदेशः तद्वदेव अनेकाच जुगोतेः हु धातुः तथाष्टु प्रत्ययान्तस्य अङ्गस्य अनेकाचः संयोगपूर्वस्य अजादि सार्वधातुकप्रत्यये परे यन् इति दृष्टवन्तः उदाहरणमपि दृष्टवन्तः भवतु ऋकारान्त धातूनाम् उदाहरणम् ऊकारान्त धातूनाम् उदाहरणम् इकारान्त धातूनां दृष्टवन्तः भवतु इदानीं ऋकारान्त धातूनाम् इर् आदेशः भवति एतदपि पूर्वं दृष्टवन्तः कुत्र तुदादिगणे चिन्तयामि तुदादिगणे दृष्टवन्तः एतानि सर्वाणि सामान्य अङ्गकार्यं दृष्ट्वा अनन्तरं त्वा प्रत्ययं प्रत्येकं धातोः योजयित्वा किं रूपं सिद्ध्यति इति पश्यामः एतानि सर्वाणि अङ्गकार्याणि ऋकारान्त धातूनां किं भवति ऋकारान्त न तु ऋकारान्त धातूनाम् इर् आदेशः भवति ऋकारान्त यथा कानिचित् रूपाणि इदानीं पश्यतु पृ धातुः अस्ति तृ इति औपदेशिकधातुः पृ धातुः वृ धातुः नृ धातुः द्वे ऋकारान्त धातवः तद्वत् दृ धातुः अस्ति ऋकारान्त धातु किं भवति ऋकारान्तस्य इर् इर् भवति वा आदेश दीयते पश्यतु श्रृ धातुः अस्ति तत्र शिर् शिर् श्रृ अथवा कृ क्षम्यताम् गुरु सर्वे ऋकारान्त तृ
Period. सर्वे ऋकारान्त धातवः एव Hmm. इदानीं ऋकारान्त धातूनां ऋतः अत्र किमपि निमित्तं नास्ति ऋकारान्त धातोः ऋकारस्य स्थाने इकारादेशः भवति इकारः तेन किं भवति शकारः तर्हि शि इ किन्तु यदा ऋकारस्य स्थाने अन् आदेशः भवति अन् इत्युक्ते अ इ उ अन् आदेशः भवति इकारस्य ऋकारस्य स्थाने तत्र रेपः अपि आदेशेन सह भवति अनुबन्धरूपेण तेन तदेव इर् इति उक्तम् अत्र तेन रूपं शिर् श्रु धातोः रूपं शिर् भवति कृ धातोः रूपं किर किर् गृ धातोः Gir. किर गिर् Gir. तृ धातोः तिर Gir. तिर् पृ धातोः किर न उदोष्ट्यपूर्वस्य ओष्ट्यवर्णपूर्वक ऋकारान्त धातोः उर् आदेशः भवति न तु इर् Hmm. It is 4A, it is 4B अथवा 5 you can make it 5 ऋकारान्त धातूनां उदोष्ट्य ओष्ट्यपूर्वक ऋकारान्त धातूनां उर् आदेशः भवति तेन किं भवति पुर् Pur. Hmm. मृ मृवकारः वकारस्य दन्त ओष्टं राइट वकारस्य उच्चारण स्थानं किं वकारस्य वदतु दन्त ओष्टं ओदौतोः कण्ठौष्टं वकारस्य दन्तौष्टं ओष्ट्यवर्णः वकारः तत्रापि उर् मकारः मृधातोः मुर् बुर् भवति अवगम्यते तद् दृष्टमेव पूर्वं बुर् इदानीं धातोः त्वा प्रत्ययं योजयित्वा किं रूपं वदतु त्वा इत्युक्ते त्वा एव चित् प्रत्ययः एव किल अनुकारि न भवति शि शे न भवति तिर् प्लस् त्वा रूपं किं Shritva. yes what is who said कथं शीर्त्वा Shir plus twa, then shir becomes sheer. how very good that's correct and the last class I think I told दिवादिगण दिव धातोः रूपं किं दिव प्लस शन प्लस टी I explained the last class वकारान्त रेपान्त धातूनां हलि परे उपदा इकः दीर्घः भवति therefore div becomes div plus ya plus t वकारान्त धातु हलि परे अलादि प्रत्यय परे उपदायाः दीर्घत्वं दीव्यति वकारान्त धातूनां this is example of vakara similarly for repanta dhatu this is repanta ऋकारान्त धातूनां इर् उर् आदेशं कृत्वा धातुः रेपान्त धातः भवन्ति तेन रेपान्त धातोः उत्तरस्य हलि हलाद अलि वर्णे परे तत्र उपधावर्णकः धातोः इकः दीर्घादेशः तेन शीर् तेन रूपं it is not shir I think I wrote it wrongly shir typo shir becomes sheer plus twa
शीर्त्वा इति रूपम् त्वान्तरूपं ऋकारान्त धातूनां त्वान्तरूपं शीर्त्वा तद्वदेव किर् प्लस् त्वा कीर्त्वा किर् प्लस् त्वा उपदा यः दीर्घ आदेशः कीर्त्वा गिर् प्लस् त्वा गीर्त्वा स्थिर प्लस त्वा तीर्त्वा फॉर्म इज तीर्त्वा राइट सर्वे अनिट् धातोः अतः इटागमनः भवति ऋकारान्त धातु इट वाज सेड वा तत्र कारिकायां न उक्तम् all ऋकारान्त धातुस् are except vru and vrung are anit only. How do you know? Please see this you have this list. So all ऋकारन्त dhatus, of course it's not applicable now anymore because why? Shmita, I said it wrongly. All ऋकारन्त dhatus are said, but ऋकारन्त धातुः रेपान्त धातुः भूत्वा रेपान्त धातुः सर्वे अन्तस्थ वर्णान्त धातुः अन्तस्थ वर्णान्त धातवः अनिट् एव therefore इट् आगमनः भवति. Understand? So all ऋकारान्त धातुस् are said, but इर् आदेशं कृत्वा इर् अथवा हुर् आदेशं कृत्वा रेपान्त धातवः भवन्ति. ते सर्वे अन्तस्थ वर्णान्त धातवः अनिटः एव अतः इटः न भवति. प्लीज नोट. इदानीं पुर् प्लस् त्वा पूर्त्वा इति रूपम्. पुर् प्लस् त्वा पूर्त्वा तद्वत् उर् प्लस् त्वा उपधायाः ह्रस्वः दीर्घादेशः भवति. उपधायाः ऊर्ध्वा तद्वदेव मुर् प्लस् त्वा मूर्त्वा मुर् प्लस् त्वा मूर्त्वा इति रूपम्. अवगम्यते? Understand? Gru dhatu we must have seen. Giram asme ekaksharam. Gita it comes. Gru udaharanatham. Gru plus pip pratyam yojayitva. Dhatoho pip pratyayah sarva paradopaha tena gru eva bhavati. Gru iti gru tatra gru ऋकारान्त धातोः गिर् आदेशं कृत्वा गिर् भवति. गिर् प्लस क्विप तेन गिर् इति प्रातिपदिकं रेपान्त प्रातिपदिकं स्त्रीलिंग प्रातिपदिकं गिर् प्लस सु प्रथमाविभक्ति एकवचन रूपं सुप्रत्ययस्य लोपः भवति तेन गिर् इति पदं सिद्ध्यति. नो इदानीम् अन्ते किम् अस्ति? क्विबन्ताः धातुत्वं न जगाति इति परिभाषया गिर् अत्र गिर् पदस्य गिर् इति पदस्य धातुसंज्ञकः अपि अक्षुण्णः एव भवति एव अस्ति एव. तेन रेपान्त धातोः पदस्य उपधायाः अपि किं भवति? इकः दीर्घः भवति तेन गी. यथा हलिपरे उपधायाः दीर्घः तद्वत् पदान्ते वर्तमानस्य रेपान्तस्य धातोः अपि उपधायाः इकः दीर्घः भवति तेन गीर्. You have seen this some other place. Repant dhatu when followed by or followed by hal or at the end of the padam
Now it is at the end of the padam. Therefore, upadayaha dirgatvam. Repaha ante asya padante ataha gi visargadeshah bhavati. Gi hi girau giraha. Giram girau giraha. Gira gir plus ta prataya. Gira gir byam gir bihi tirupam. So giram is shashti bhagavachan. Giram aham asmi ekaksharam Gita. Okay. So guru dhatu. So what is guru dhatu? Tadapi kutra pedashtam kutra mandaka upani vikirati ga somya vi purvaka guru dhatu. Sudadi conjugation vi kru plus sha plus tit. Guru dhatu ho iradesham kurtva kir bhavati kir plus a kira kira plus ti kirati vikirati ha somya comes in mandaka upanishad. You can see this dhatu. All this. Tatra dhatu in karmani api asmaभिः दृष्टं कर्मणि रूपं किं तत्र Tiryate. कर्तरि रूपं तृ प्लस श प्लस टिप् कर्मणि तृ प्लस यक् प्लस ते Yak. इदानीं वदतु कर्तरि रूपं किं भवादि कांजुगेशन भवादि गण Tarati. धातुः हाँ Tarati. तत्र ऋकारस्य इर् आदेशः भवति वा न भवति वदतु महिता एरादेशः कदा भवति भरतजाजी तृधातोः लट् रूपं प्रथमा पुरुष एकवचन रूपं किम् there upada there is rikara will it be replaced by repa rikarantasya rikaranta dhatunam ir adeshah bhavati va na bhavati why rikaranta dhatoh ir adeshah api angakaryam ikah gunadeshah api angakaryam eva अतः युगपत् यदा अंगकार्याणि एकस्मिन् स्थले युगपत् भिन्नानि भिन्न अंगकार्याणि एकस्मिन् स्थले भवति तर्हि यत् अंगकार्यं परः परमुक्तम् अस्ति तदस्य तदेव भवति तस्य प्रसक्तिः एव भवति when two angakaryas are happen in a situation given situation that angakarya which is said later means in the sutra order paraha the sutra order which is said later the later one comes first served so the later one is gunadesha is just for your understanding. This Iradesha number is 7100. And Gunadi Angakarya is 7384. Which is para? Later. 100. Guna Vriddhi Angakaryani Parasutrani. Parat. That will overrule this. Therefore, Thru will become Thru followed by Saradhataka Pit Angakaryam Thru Tar Rukara will becomes Gunadesha Ar, not Tir. Therefore, Tarati, Tarataha, Taranti, Tirup. Whereas here, Tru plus Yak plus Te, Kitvat, Angakaryam Nabhavati. Angakarya se Nishedaha Bhavati. Ataha 384 is not applicable. Only 7100. Rutaha, Vikarantasya, Iradesham Kurutva, Tir. Tir plus Ya plus Te. Tir. Repanta dhatoho uttarasya dalipare alvarne pare upadayaha idadeshaha tena Tiri. therefore tiryate iti karmani yupam bhi अस्मभिः दृष्टमेव कर्मणि तीर्यते understand please note the difference
नौ त्वान्तरूपं दृष्टवन्तः ऋकारान्त धातोः तद्वत् इदानीं नंबर 6 नलोपि धातूनां नकारलोपः तदपि अङ्गकार्यं नलोपि धातु नकार नलोपि इत्युक्ते किम् यस्मिन् धातौ नकारः अस्ति सः धातुः तस्य धातोः नकारः उपदा रूपेण वर्तते सः नकारः धातु दृश्यते किन्तु धातुः न इदित् अनिदित् यस्मिन् अनिदित् धातु उपदा नकारः दृश्यते तस्य धातो तस्य नकारस्य उपदा तस्य धातोः उपदा नकारस्य किं भवति कित् प्रत्यये कित् ङित् प्रत्यये परे लोपः हलन्त अनिदिताम् उपदा नकारस्य कित् ङित् प्रत्यये परे लोपः भवति यथा अस्माभिः दृष्टं ध्वंस् धातुः ध्वंस् प्लस त्वा ध्वंस् प्लस ता प्रत्यय अथवा त्वा प्रत्यय किं रूपम् इदानीं पश्यतु ध्वंस् इति धातु तत् ध्वंस् इति रूपं ध्वंस् तत्र अनुस्वर कथं भवति अपदान्त नकारस्य जलि परे अनुस्वारः तत्तु अनुस्वारादेश कदा भवति तत्तु अन्ते उक्तम् अतः सूत्रक्रमेण सर्वाणि कार्याणि कृत्वा अन्ते एव करणीयम् यद्यपि ध्वंस् इति दृश्यते धातोः रूपं तथापि अस्माभिः ज्ञातुं शक्यते तत्र अनुस्वारः तु नकारः एव अनुस्वाररूपेण दृश्यते ध्वंस् इति धातुः तद्वदेव भ्रंश भ्रंश धातुः इत्युक्ते भ्रंश अकारस्य अनुस्वर आदेशः अन्ते भवति अन्ते ये भवति न तु आरम्भे त्रिपाद्यां वर्तते अन्ते एव भवति न तु आद्य अतः भ्रंश उपदा नकारस्य अनुस्वारादेशः अतः यत्र यत्र अनुस्वारः दृश्यते तत्र तत्र ज्ञातुं शक्यते अनुस्वारः एव तथा नकारः एव अनुस्वाररूपेण दृश्यते इति तद्वत् बन्द तदपि बन्द धातुः अस्ति इन्द् धातुः अपि एते सर्वे अनिदित् धातोः नकारः दृश्यते उपधारूपेण इदानीं तत् त्वात् प्रत्ययं योजयित्वा किं रूपम् अस्तु यथा अस्माभिः त प्रत्यय विषये दृष्टवन्तः ध्वंस् प्लस् त उपधानकारस्य लोपः भवति ध्वस्तः इति रूपं किल तद्वत् अत्रापि ध्वंस् प्लस् त्वा उपधानकारस्य लोपः भवति तेन किं रूपम् ध्वस्त्वा धातुः अपि अनिट् एव अनिट् धातुः अनिट् धातुः अतः रूपं भवति उपधानकारस्य लोपं कृत्वा ध्वस् प्लस् त्वा ध्वस्त्वा उपधानकारस्य लोपं कृत्वा ध्वस् किन्तु ध्वंस् धातुः द्रष्टव्यं सेट् वा अनिट् वा चिन्तयामि तत्र ध्वंसु इति ऊदित्
रूपं वेट् अस्ति कथं पश्यतु द्वंस् धातुः उदितः उदित धातुः ध्वंस कुत्र तत् उदित धातु क्षम्यताम् उदित धातुः उदितो वा इति सूत्रेण उदित धातुस् विल बी कंसिडर्ड विकल्पेन सेट् भवति त्वा प्रत्यये परे तेन ग्रसु शमु दमु एते सर्वे उदित धातवः अस्याम् आवल्यां द्रष्टुं शक्यते शम्भु शुभु सर्वे तत्र द्वंस् अपि अस्ति द्वंस् धातुः उदित धातुः उदित धातोः स्रंसु भ्रंसु स्रंसु सर्वे सर्वे भ्रंशु अत्रापि अस्ति 81 82 द्वंसु अवस्रंसने भवादिगण धातुः कित् प्रत्यये त्वा प्रत्यये परे विकल्पेन इट् आगमः भवति विकल्पेन इट् इत्युक्ते ता प्रत्यय विषये इट् सेट् अनिट् भवति किन्तु त्वा प्रत्यय विषये वेट् भवति तेन रूपद्वयं द्वस्त्वा इति एकं रूपम् अन्यरूपं द्वंस् प्लस् इत्वा तेन द्वंस् उपदान नकारस्य अनुस्वारादेशं कर्तुं शक्यते कृत्वा द्वंस् इत्वा ता प्रत्ययरूपम् अस्माभिः पूर्वं दृष्टमेव दस्तः इति रूपं यद्यपि धातुः वेट् तथापि ता प्रत्ययस्य कृते अनिट् भवति दस्त्वा इति एकं रूपं किन्तु अत्र द्वंस् धातोः रूपद्वयम् अतः द्वंस् इत्वा ज्ञातव्यं धातुः द्वंसु इति उदित धातुः उदितो वा इति सूत्रेण त्वा प्रत्यये परे किं भवति विकल्पेन इट् भवति 7 to 56 भ्रंश प्लस त्वा भ्रंश धातोः रूपं किं भ्रंश अपि भ्रंश प्लस त्वा भ्रंश अपि उदित धातुः एव तत्रापि रूपद्वयमस्ति भ्रंश धातुः अपि उदित धातुः एव भ्रंश तत्रापि रूपद्वयं तेन किं रूपं भ्रंश प्लस त्वा भ्रंश प्लस इत्वा त्वा प्रत्यय परे उपदानकारस्य लोपः लोपं कृत्वा भ्रश प्लस त्वा शकारस्य स्थाने मूर्धन्ये शकारादेशः अनन्तरं ष्टुत्वं कृत्वा भ्रष्ट्वा इति एकं रूपम् अत्र भ्रंशित्वा भ्रंशित्वा इति रूपद्वयम् अनन्तरं बन्ध धातुः न तु उदित बन्ध इति धातुः बन्धने क्रयादिगणे वर्तते किन्तु उपदानकारः धातुः अनित् धातुः नकारः अस्ति नकारस्य स्वाप्रत्यये परे किं भवति लोपः भवति बन्ध प्लस त्वा बद्ध्वा अनिदित् धातुः अलादि प्रत्यये किति ङिति प्रत्यये परे उपदानकारस्य लोपं कृत्वा बद्ध अनन्तरं जषन्तस्य परस्य तकारस्य दकारादेशः भवति अनन्तरं जश्वसन्धिं कृत्वा बद्ध्वा having bound understand similarly इन्द् धातुः तदपि अनिदित् धातुः पदा वर्णः नकारः तस्य किति ङिति प्रत्यये परे किं भवति तस्य लोपः भवति लोपं कृत्वा किं रूपम् इन्द् बट इन्द् धातु इस् तकारान्त धातुः एतद् धातुः चिन्तयामि सेट् इति
कथं सेट् दकारान्त धातु कृपया पश्यतु अत्र नास्ति दकारान्त अस्ति वा कुर्द् क्षुद् वृद्ध बन्ध इति एते धातवः सन्ति किन्तु इन्द् धातुः नास्ति अतः इन्द् धातुः सेट् धातुः सेट् धातुः इट् आगमः भवति इत्वा तेन रूपं किम् इन्दित्वा इन्दित्वा इति रूपम् ओके एतेषां ता प्रत्ययरूपं किम् इन्द् प्लस् ता already we have seen this so I'm not explaining इन्द् प्लस् ता इन्द् प्लस् ता त्वा प्रत्यय विषये okay sorry इन्द् प्लस् त्वा इन्दित्वा that's fine okay ता प्रत्यय now ता प्रत्ययं योजयित्वा किं रूपम् ता प्रत्यय is उपदानकारस्य किं भवति अनिदितः अनिदितः उपदानकारस्य धातु is yes इन्द् धातुः चिन्तयामि it is which conjugation रुदादि conjugation yes रुदादि conjugation it is त्वा त्वा प्रत्यय विषये यत्र त्वा okay that is not क्षम्यतां I think I confused उदितो वा it is विकल्प it is state only for त्वा for ta pratyaya what will happen it agama bhavati va na bhavati चिन्तनीयम् it bhavati va na bhavati id dhatuh it is anidit dhatuh just a minute we think it's 24 I know the form it is iddaha but okay if that is so then why it doesn't happen here चिन्तनीयम् इन्द् प्लस् त्वा इन्दित्वा ओके उपदानकारस्य लोपः because it is said itagama whereas in the case of ta pratyaya I think I taught but I forgot what is that it happens you have to check dakaranta dhatu in the case of nishta pratyaya rules I have to see Chamita. I don't know what is that. I did check that. One minute. Let me give me a minute. We have seen the form in the case of Nishta. Just a minute. I'll find out why you should. Sri. This is a rule. Okay. Chamita. This Tuoshvi and Dhatu is having Ikara as ether. So this Inda Dhatu is Idid Dhatu. Therefore, in Nishta Pratyaya Pare, itagama na bhavati. Therefore, Rupam is iddaha. So, Dhatu is in the plus ta. Upadeshika Rupam is Dhatu is indi. E is it. Idid Dhatu. Idid Dhatu ho. Nishta Pratyaya Pare, Dhatu ho anit bhavati. Therefore, no itagama. Whereas in this case, itagama comes. That is tva pratyaya, whereas here nishta pratyaya pare iti dhatoho itahona bhavati. Therefore, chit pratyaya pare upadanakarasya lopam kritva id plus ta, then this becomes dha datvam, then jashtvam, tena iddaha iti rupam. Iddaha means fuel. Iddaha, indanam comes from this dhatu only.
So Nishta Pratyaya, so many things are already we have seen, but you need to remember. For that we have to know the Aupadeshika Rupam. Dhatoha Aupadeshika Rupam Idit Dhatuhu. Idit Dhatunam Vishaye Nishta Pratyayasya it agamaha na bhavati. By that rule. Idito Nishtayam, Shvi Idito Nishtayam, Nishta Pratyaye Pare, Iditaha Dhato. Iditaha Dhatunam Krite Nishta Pratyayanam, Nishta Pratyaye Pare, it agamaha na bhavati. Yada dhatuhu idit bhavati. Tada Nishta Pratyayasya it Valadi Adadhatuka Nishta Pratyayasya it na bhavati. That's a rule. We have seen in Nishta, you have to recall. Just making you connect with Tva. In the case of Tva, there is Itagama. In the case of Nishta, there is no Nishta. There is no Itagama because of this rule. Dhatu having Ikara as Ita letter. Iditaha. Iditaha is Dhatu having Ikara as It Dhatu. Iditaha Vishaye Nishtayam Nishta Pratyaya Pare Nishta Pratyayasya. That is the Tavatu Pratyayasya Itagama na bhavati. Whereas Tva Pratyaya is not Nishta. Dhatu is Set Eva. Therefore, comes Itagama comes. Therefore, in the Tva. Understand? Is it clear? Yes, sir. Yes. Okay. Fine. I think we will stop here. We have seen Nishta Pratyaya. Please connect with Nishta Pratyaya. There is some connection between Tva and Nishta. Like Uditova, for example. So in the case of Udit Dhatu, Tva Pratyaya Pare, Ittagama is Vikalpyate. Yatra Vikalpyate, Tatra Ishtayam Krute, Anit Bhavati Dhatuhu. These are connected. Connection you have to see and then apply. Okay, fine. We'll stop here. Om Purnamadav Purnamidham Purnat Purnamadachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. If we don't know this form, then how do we use this form in the language? Therefore, be familiar with these forms. You know the rules, it's okay. Don't know the rule also, it is fine. We are learning the rules. The point is we have to know the forms. That's important. Okay. Yes, Guruji. Dhanyavadaha. ಧನ್ಯವಾದಗಳು. ಧನ್ಯವಾದ ಗುರುಜಿ.